श्री गुरुभ्यो नमः। भूषणसारः नामार्थनिर्णयः। तत्र लिंगविषये विचारः। लिंगं नाम किम् इति प्रश्नः। तत्र अस्मिन् प्रकरणे लिंगं द्विविधम् इति अंगीकुर्वन्ति वैयाकरणाः। यद्यपि पुल्लिंगं स्त्रीलिंगं नपुंसकलिंगम् इति त्रिविधं लिंगं विद्यते, तत्सर्वं गृहीत्वा तत्सर्वमपि लिंगं द्विविधं। केन प्रकारेण इत्युक्ते शास्त्रीयं लिंगं लौकिकं लिंगम् इति अनेन प्रकारेण। लौकिकं लिंगम् इत्युक्ते लोकप्रसिद्धं लिंगं। लोकप्रसिद्धं लिंगं किं रूपम् इति पृष्टे तत्र स्तनकेशवती स्त्री स्यात् लोमशः पुरुषः स्मृतः उभयोः अन्तरं यच्च तदभावे नपुंसकम् इति पुंस्त्वस्य लक्षणं स्त्रीत्वस्य लक्षणं नपुंसकत्वस्य च लक्षणम् अत्र उक्तम्। एतादृशलक्षणलक्षितं त्रिविधं लिंगं लौकिकम् इत्युक्ते लोके सर्वैः अपि आद्रियते इदं लिंगम्। परन्तु लोकप्रसिद्धं लिंगं विद्यते। यतः लोके सर्वेपि जनाः जानन्ति, सर्वोपि लोकः जानाति किं नाम पुंस्त्वम् एतादृशमेव इति। परन्तु एतदेव लिंगं पर्याप्तं वा इति चेत् व्याकरणशास्त्रे एतद् लिंगं पर्याप्तं न भवति इति अयम् एकः विषयः। अन्यः विषयः, लोकः किम् अवगच्छति, इदं लिंगं लौकिकम् इदं लिंगं कुत्र अस्ति इति पृष्टे पदार्थे एव अस्ति इति लोकः जानाति। एवञ्च इदानीं विषयद्वयं मया उक्तं। लिंगं लौकिकं लिंगं, तच्च लिंगं कुत्र अस्ति इति पृष्टे अर्थम् आश्रित्य विद्यते, अर्थपरिच्छेदकं विद्यते इति ज्ञातः। लिंगं च लिंगं नाम लिंगं काचन जातिः इति एकः पक्षः, जातिः नास्ति इति एकः पक्षः इति पक्षद्वयं व्याख्यायां विवृतं। लिंगं जातिः इति पक्षे लिंगम् इत्युक्ते तत्र एकं लिंगं स्वीकरोति। लिंगविशेषम् इत्युक्ते पुंस्त्वं। पुंस्त्वम् इति यत् लिंगं तच्च लिंगं जातिरूपम् इति अङ्गीकारे जातिव्यक्त्योः समवायः इति न्यायेन तच्च पुंस्त्वं तस्मिन् पदार्थे इत्युक्ते व्यक्तौ समवायसम्बन्धेन विद्यते अस्ति, तं च पदार्थं समवायसम्बन्धेन परिच्छिनत्ति इति अङ्गीकर्तव्यं। जातिः नास्ति इति पक्षे तावत् स्वरूपसम्बन्धेन तं पदार्थं परिच्छिनति इत्येवम् अङ्गीकर्तव्यम्। इति तत्र भेदद्वयं वर्णितं विद्यते व्याख्यायां कश्चन विषयः। एतत् पर्याप्तं वा इति पृष्टे न पर्याप्तं। तत्र वयं किं कुर्मः, इदानीं लौकिकं लिंगं त्रिविधम् इति उक्तं, तस्य लक्षणमपि उक्तं। तदेव यदि अङ्गीक्रियते तर्हि केषांचित् शब्दानां विषये किम् अनुपपत्तिः भवति। किम् इत्युक्ते तस्मिन् पदार्थे लौकिकं पुंस्त्वं भवति, परन्तु तस्य पदार्थस्य वाचकः स्त्रीलिंगः भवति, वाचकशब्दः स्त्रीलिंगः भवति। एवं विपरीतक्रमेण तत् वाच्यपदार्थगतलिंगं स्त्रीत्वविशिष्टं स्यात्, स्त्रीत्वपरिच्छिन्नं भवति, स्त्रीत्वावच्छिन्नं भवति, परन्तु तद्वाचकः शब्दः तावत् पुल्लिंगः भवेत्। एवं रीत्या वाच्यवाचकयोः यदि लौकिकमेव लिंगम् अङ्गीकुर्मः तर्हि वाच्यवाचकयोः मध्ये किं वाचकनिष्ठलिंगापेक्षया वाच्यनिष्ठं लिंगं विरुद्धम् इति उपपत्तिः न भवेत् तयोः लिंगयोः। इत्युक्ते शब्दः एकः विषयः, किञ्च शब्दः पुल्लिंगः, शब्दः स्त्रीलिंगः, शब्दः नपुंसकलिंगः इत्यपि व्यवहारः अस्ति। एवञ्च अर्थगतं लिंगमेव लोकः जानाति, शब्देपि किञ्चित् लिंगम् अङ्गीकर्तव्यम् इति अस्माकं सिद्धान्तः। तर्हि अर्थनिष्ठं लिंगं शब्दनिष्ठं लिंगम् इति लिंगद्वयम् अङ्गीक्रियते। भवतु
शब्दनिष्ठं लिङ्गं विद्यते किल तदपि लिङ्गं लौकिकं वा इत्युक्ते शब्देपि स्तनकेशवती स्त्री स्यात् इति तादृशलक्षणलक्षितं स्त्रीत्वं विद्यते वा शब्दे लोमशः पुरुषः स्मृतः इति तादृशलक्षणलक्षितं पुंस्त्वं विद्यते वा इति पृष्टे शब्दे तादृशलिङ्गं तावत् नैव सम्भवति तर्हि किं वा कर्तव्यम् इति प्रश्नः शब्दे विद्यमानं लिङ्गं कीदृशम् एवं च शब्दे विद्यमानं लिङ्गं शब्दे लिङ्गम् एकम् अङ्गीकर्तव्यम् इति सिद्धं तच्च लिङ्गं कीदृशम् इति ज्ञेयं तादृशशब्दवाच्यं लिङ्गं विद्यते किल तादृशशब्दवाच्यगतलिङ्गं विद्यते किल वाच्यनिष्ठं लिङ्गं विद्यते किल तच्च लौकिकमेव अङ्गीकर्तव्यं वा यदि लौकिकम् क्रियते तर्हि विरोधः भवति किल इदानीं पुरुषं लौकिकपुंस्त्वविशिष्टव्यक्तिम् उद्दिश्य मित्रम् इति शब्दः प्रयुज्यते इदानीं सः शब्दः तावत् नपुंसकलिङ्गः तर्हि शब्दनिष्ठलिङ्गम् आदाय यदि पश्यामः तर्हि विरोधः अपि भवति एवञ्च किम् इदानीम् अङ्गीकृतम् एतत् सर्वं परिहर्तुं शास्त्रीयं लिङ्गम् एकम् अङ्गीक्रियताम् किं तत् इत्युक्ते तत्सर्वं त्वया उक्तं सत्वरजस्तमोगुणानां तत्र आधिक्यं तदनन्तरं तावत् उपचयः अपचयः साम्यम् इति अङ्गीकृतम् एवमेव ग्रन्थे अस्ति तत्र संशयः स्यात् सत्वरजस्तमोगुणानां त्रयाणामपि आधिक्यं त्रयाणामपि किम् अपचयः त्रयाणामपि साम्यम् इति यदि अङ्गीकुर्मः तदानीं सदा तस्य साम्यमेव भवति त्रयाणामपि गुणानाम् आधिक्यम् इत्युक्ते तर्हि त्रयः अपि गुणाः समानाः एव भवेयुः त्रयाणामपि गुणानां तावत् हीनता इति यदि तदानीमेव एवं क्लेशः भवति परन्तु ग्रन्थे एवं विद्यते प्रायः सत्त्वगुणस्य यदि आधिक्यं तर्हि पुंस्त्वं तथा वा तत्र रजोगुणस्य यदि आधिक्यं तर्हि स्त्रीत्वं तमोगुणस्य यदि आधिक्यं तर्हि नपुंसकत्वम् इत्येवं रीत्या स्यात् परन्तु ग्रन्थे एवमेव विद्यते इति वदतु कश्चन पृच्छेत् कथम् इति भवतु एवं च एतादृशं लिङ्गम् इदानीं सत्वरजस्तमोगुणान् आधारीकृत्य किञ्चित् लिङ्गम् उक्तं किल तच्च लिङ्गं शास्त्रीयं तच्च लिङ्गं कुत्र विद्यते इति पृष्टे शब्देपि तत् लिङ्गं विद्यते अर्थेपि तत् लिङ्गं विद्यते इति अङ्गीकर्तव्यम् एवं च किमायातं एतावता विचारेण अर्थे तावत् द्विविधस्यापि लिङ्गस्य सम्भवः अस्ति लौकिकलिङ्गस्य शास्त्रीयलिङ्गस्य शब्दे तावत् लौकिकलिङ्गं न सम्भवति शास्त्रीयमेव लिङ्गं सम्भवति अवगतं वा इदानीं समाप्तं तदनन्तरं तर्हि कश्चन शब्दः एतल्लिङ्गकः इति व्यवहारः मित्रशब्दः मित्र इति प्रत्ययं विहाय केवलं प्रातिपदिकम् आदाय वयं व्यवहरामः प्रत्ययेन साकं न केवलं प्रातिपदिकं मित्र इति प्रातिपदिकं तावत् नपुंसकलिङ्गं दार इति प्रातिपदिकं स्त्रीलिङ्गं तदनन्तरं कळत्र इति प्रातिपदिकं स्त्रीलिङ्गम् इति वदामः तर्हि एतेन किं जातं तस्मिन् शब्दे लिङ्गं विद्यते इत्यर्थः मित्र इति प्रातिपदिके किं नपुंसकत्वं विद्यते दार इति प्रातिपदिके पुंस्त्वं विद्यते कळत्र इति प्रातिपदिके नपुंसकत्वं विद्यते मित्र इति प्रातिपदिके पुंस्त्वं नपुंसकत्वमेव किल उक्तं मया मित्र इत्यत्र नपुंसकत्वं विद्यते भवतु परन्तु तदनन्तरं कश्चन प्रत्ययः प्रयुज्यते किल मित्र इति प्रातिपदिके नपुंसकत्वं विद्यते मित्र इति शब्देन यः उच्यते तस्य प्रातिपदिकस्य वाच्यः यः विद्यते कः विद्यते सखा विद्यते तद्गतं लिङ्गम् इदं प्रातिपदिकं प्रतिपादयति वा आं प्रतिपादयति तर्हि मित्रम् इत्युक्ते किं ज्ञायते तत्र नपुंसकत्वं मित्र इति शब्दगतं तदेव नपुंसकत्वं मित्रशब्दवाच्यावच्छेदकमपि इति
वाच्यनिष्ठमपि इति अच्युतावच्छेदकं சொல்லணுமா तच्च अवगतं वा एवञ्च तदुभयं तर्हि मित्रम् इत्युक्ते किं ज्ञायते नपुंसकत्वं मित्रशब्दे विद्यते इत्यपि ज्ञायते मित्रशब्दवाच्यनिष्ठम् इदं नपुंसकत्वम् इत्यपि ज्ञायते तर्हि अवगतं वा तच्छब्दनिष्ठं तच्छब्दनिष्ठ जातिवाचकं च एवञ्च एतत् शब्द वाच्यं भवति एतत् शब्द सत्यम् एतत् शब्द वाच्यगतमपि तत् तत्प्रतिपाद्यं लिङ्गं साक्षात् वाच्यं न भवति अपि तु किं तन्निष्ठत्वेन यतः परिच्छेदकत्वेन तस्य अन्वयः तदेव किम् उक्ति तच्च लिङ्गम् अर्थपरिच्छेदकम् तच्च अनन्तरं वदामि अहम् अवगतं वा भवतु इदानीं मित्रशब्द वाच्यार्थगतं लिङ्गं किं रूपं भवति इति पृष्टे लौकिकमेव यतः सः पुमान् विद्यते तर्हि इदानीं मित्रम् इत्युक्ते तच्छब्दनिष्ठं लिङ्गं तावत् नपुंसकरूपं तच्च अर्थगतं नपुंसकलिङ्गं प्रतिपादयति इत्युक्ते तस्मिन् अर्थे नपुंसकत्वं नास्ति अपि तु पुंस्त्वं विद्यते किल इति प्रश्ने तर्हि वाच्यनिष्ठं तावत् द्विविधं लिङ्गं तस्मिन् वाच्ये पुंस्त्वमपि विद्यते तच्च पुंस्त्वं किं रूपं शास्त्रीयं पुंस्त्वं नपुंसकत्वमपि अङ्गीकर्तुं शक्नुमः कीदृशं नपुंसकत्वम् इत्युक्ते लौकिकं नपुंसकत्वम् अङ्गीकर्तुं शक्नुमः इदानीम् उभयोः लिङ्गयोः मध्ये किं लिङ्गं ग्राह्यम् इति प्रश्नः तदानीं वदति यदि प्रातिपदिकस्य लिङ्गं नियतं विद्यते इत्युक्ते अस्य प्रातिपदिकस्य इदमेव लिङ्गं यदि नियतलिङ्गं विद्यते तत् प्रातिपदिकं तर्हि प्रातिपदिकस्य नियतलिङ्गत्वात् प्रातिपदिकस्य नपुंसकत्वात् तद्वाच्यार्थगतलिङ्गमपि नपुंसकत्वमेव अङ्गीकर्तव्यम् तच्च नपुंसकत्वं किं रूपं लौकिकरूपं शास्त्रीयरूपं लौकिकरीत्या तत्र किं लिङ्गं विद्यते पुंस्त्वं विद्यते पुंस्त्वनपुंसकत्वयोः विरोधात् तत्र इदानीं कस्य प्राधान्यं देयम् इति पृष्टे शब्दस्य प्राधान्यं देयम् इति कारणात् नपुंसकशब्दवाच्य अर्थगत नपुंसकत्वस्य शास्त्रीयस्य एव प्राधान्यं तर्हि लौकिकं त्यज्यते यदि तावत् इदानीं मित्रशब्देन किञ्चित् उच्यते मित्रशब्देन यदुच्यते तस्मिन् तावत् लोमशः पुरुषः स्मृतः इति तादृश पुंस्त्वं नास्ति नपुंसकमित्रम् इति स्वीकुरु तत्र किं जातं लौकिकरीत्यापि नपुंसकत्वं विद्यते शास्त्रीयमपि नपुंसकत्वं विद्यते शास्त्रीयनपुंसकत्वस्य आश्रयणे कः हेतुः इत्युक्ते तद्वाचकशब्दः नपुंसकलिङ्गः तद्वाचकशब्दस्य नपुंसकत्वात् कस्य शब्दस्य मित्रशब्दस्य नपुंसकत्वात् तद्वाच्यार्थगतलिङ्गं नपुंसकत्वं ग्राह्यम् इति कारणात् तत्र शास्त्रीयं लिङ्गं नपुंसकत्वम् अङ्गीक्रियते अस्माकं सौभाग्यवशात् तत्र लौकिकं लिङ्गमपि कीदृशं विद्यते नपुंसकरूपमेव एवं च उभयोः तावत् उभयोः अपि ग्रहणे क्लेशः नास्ति यदि तावत् शब्दप्रतिपाद्यलिङ्गापेक्षया तन्निष्ठं वास्तविकं लिङ्गं विरुद्धं स्यात् तर्हि शास्त्रीयमपि लौकिकमपि तत् त्याज्यमेव अवगतं वा केचन शब्दाः अस्य उदाहरणं वदति पदार्थः व्यक्तिः वस्तु इति शब्दत्रयं स्वीकरोति पदार्थः इति शब्दः नित्यपुल्लिङ्गः पदार्थ इति प्रातिपदिकं शब्दः इति मास्तु पदार्थप्रातिपदिकं तावत् नित्यपुल्लिङ्गं
व्यक्तिप्रातिपदिकं नित्यस्त्रीलिङ्गं, वस्तुप्रातिपदिकं तावत् नित्यनपुंसकलिङ्गं। परन्तु पदार्थ इति प्रातिपदिकवाच्यं किम् इत्युक्ते लोके विद्यमानाः सर्वेपि पदार्थाः, ते पदार्थाः किं रूपाः सन्ति, किं लिङ्गविशिष्टाः सन्ति इति पृष्टे केचन पदार्थाः लौकिकपुंस्त्वविशिष्टाः, केचन लौकिकस्त्रीत्वविशिष्टाः, केचन लौकिकनपुंसकत्वावच्छिन्नाः सन्ति। परन्तु पदार्थशब्दवाच्यत्वेन यदा ते गृह्यन्ते तदानीं तत्र यदि तन्निष्ठं लौकिकं स्त्रीत्वं स्वीकुर्मः तर्हि परस्परविरुद्धलिङ्गयोः एकत्र समावेशः न भवति। अतः वयं किं कुर्मः, तत्र प्रसिद्धस्त्रीत्वं त्यजामः, तन्निष्ठं लौकिकं, प्रसिद्ध इति मास्तु, तन्निष्ठलौकिकं नपुंसकत्वं त्यजामः, शास्त्रीयमेव पुंस्त्वं स्वीकृत्य तादृशशास्त्रीयं पुंस्त्वसमूहानां किम् उपचयरूपपुंस्त्वविशिष्टत्वेन तं पदार्थं स्वीकुर्मः। पुल्लिङ्गपदार्थविषये तावत् यदि लौकिकरीत्यापि पुंस्त्वमेव तत्र विद्यते तर्हि उभयोः समावेशः अस्तु नाम तत्र अस्माकं क्लेशः नास्ति इति अस्माकं सिद्धान्तः। एवमेव व्यक्तिशब्दविषये वस्तुशब्दविषये अपि विचारः। तदनन्तरं येषां शब्दानां येषां प्रातिपदिकानां लिङ्गं नियतं नास्ति तत्र कथं, कुत्र तटशब्दः, तट इति, तटः इत्यत्रापि तटप्रातिपदिकं, तटी इत्यत्रापि तटप्रातिपदिकं, तटम् इत्यत्रापि तटप्रातिपदिकम्। एवं प्रातिपदिकमादाय एव एते विचाराः भवन्ति। परन्तु यदा तट इति प्रातिपदिकं कश्चन प्रयोक्तुम् इच्छति तदानीम् इदं प्रातिपदिकं मया स्त्रियां प्रयोक्तव्यम् इति यदि तस्य तादृशविवक्षा विद्यते तदानीं तटप्रातिपदिकं किं लिङ्गं भवति, स्त्रीलिङ्गं भवति। एवञ्च तट इति प्रातिपदिकं स्त्रीलिङ्गं, एवञ्च तट इति प्रातिपदिकवाच्यं किम् इत्युक्ते स्त्रीत्वविशिष्टतटव्यक्तिः। एवञ्च शब्दे यत् लिङ्गं विद्यते शब्दः किं करोति, स्वयमपि शब्दः तल्लिङ्गविशिष्टः भवति, तादृशशब्दवाच्योपि तल्लिङ्गविशिष्टः भवति। एवञ्च तदेव प्रातिपदिकं तादृशलिङ्गमपि स्वस्मिन् यत् लिङ्गं विद्यते, स्वस्मिन् इति कः गृह्यते, शब्दः, वाचकः, प्रातिपदिकं गृह्यते, स्वस्मिन् यत् लिङ्गं विद्यते तदेव लिङ्गं तत् प्रातिपदिकं स्ववाच्येपि विद्यमानत्वेन बोधयति, विरोधः न भवति। पुरिञ्जिता। एवं च तटशब्दविषये तत्र इदानीम् अयं प्रयोक्ता तावत् तट इति प्रातिपदिकं स्त्रियां प्रयोक्तुम् इच्छति इति कारणात् तत् द्योतयितुं प्रत्ययाः भवन्ति। तत्र यदि स्त्रीप्रत्ययः तर्हि तटी, यदि नपुंसकलिङ्गे तर्हि अमादेशे तर्हि तटम् इत्येवं रीत्या भवति। एवञ्च तत्सर्वं द्योतकं। किं द्योतकम्, इदानीम् इदं प्रातिपदिकं स्त्रीत्वविशिष्टं, स्त्रीलिङ्गः इत्युक्ते स्त्रीत्वविशिष्टः अयं शब्दः, इदं प्रातिपदिकम् इत्यर्थः। तर्हि तत्र पश्यतु, तत्र स्त्रीत्वस्य प्राप्तिरेव नास्ति। किमर्थं, ये पदार्थाः, ये वाच्याः, येषु वाच्येषु स्त्रीत्वमेव न सम्भवति अचेतनत्वात्, किञ्च लिङ्गमेव न सम्भवति। किं कारणम् इत्युक्ते लौकिकं लिङ्गं नैव सम्भवति। तत्र स्त्रीत्वमपि नास्ति, नपुंसकत्वमपि नास्ति, तयोः भेदः अपि नास्ति। उभयोरन्तरं च तदभावे नपुंसकं, स्त्रीपुंसयोः मध्ये यः भेदः, तादृशभेदाभावे सः नपुंसकः इत्युच्यते। तादृशभेदाभावस्य सम्भवः एव नास्ति तटादिषु। तर्हि तत्र सर्वथा अस्माभिः किं ज्ञेयं स्वीकर्तव्यं, शास्त्रीयमेव। अवगतं वा? सामान्यव्यवहारेषु तटं दृष्ट्वा अयं तटः पुमान्, इयं तटी स्त्री इति तादृशबोधस्य आवश्यकता नास्ति।
परन्तु शब्देन यदा प्रतिपाद्यते सामान्यतया तटस्य दर्शनवेलायाम् अस्मिन् तटे तावत् किं पुंस्त्वं विद्यते, स्त्रीत्वं विद्यते, नपुंसकत्वं विद्यते, तच्च पुंस्त्वं लौकिकं शास्त्रीयम् इत्यादीनां सम्भवः एव नास्ति। परन्तु शब्देन यदि प्रतिपाद्यते तर्हि शाब्दबोधे यः तटः अथवा या तटी भासते तदानीं तस्य पदार्थस्य शाब्दबोधविषयीभूतस्य पदार्थस्य परिच्छेदकत्वेन किञ्चित् लिङ्गम् अपेक्ष्यते। परिच्छेदकत्वेन अवच्छेदकत्वेन किञ्चित् लिङ्गम् अपेक्ष्यते। तच्च लिङ्गं लौकिकं नैव सम्भवति इति कारणात् शास्त्रीयमेव अङ्गीकर्तव्यम्। इदानीं तटी इति प्रयुक्तम् इति कारणात् सत्वरजस्तमसाम् अपचयः न्यूनता अङ्गीकर्तव्या। एवं सर्वं भवति। अवगतं वा? इति पश्यतु। अयम् एकः विषयः। सत्वरजस्तमोगुणानां साम्यावस्था नपुंसकत्वम्, आधिक्यं पुंस्त्वम्, अपचयः स्त्रीत्वं, तत्तच्छब्दनिष्ठं तत्तच्छब्दवाच्यं च तदेव। एवं च इदं लिङ्गत्रयम्। इदानीं किं शब्दविषये शास्त्रीयमेव लिङ्गं सम्भवति, अर्थविषये लौकिकमपि लिङ्गं सम्भवति, शास्त्रीयमपि लिङ्गं सम्भवति। यदि शब्दवाच्यलिङ्गं स्वभावतः अर्थनिष्ठं लिङ्गं च यदि समानं तर्हि लौकिकशास्त्रीययोः समावेशः इत्येवम् अस्माकं सिद्धान्तः। शास्त्रस्य त्यागः मास्तु इति। शास्त्रप्रसिद्धलिङ्गस्य त्यागः मास्तु, लोकप्रसिद्धलिङ्गस्यापि ग्रहणे क्लेशः नास्ति इति कारणात् एवम् उक्तं। तत्तच्छब्दनिष्ठं तत्तच्छब्दवाच्यं च इत्युक्ते तत्तच्छब्दः नाम कश्चन कः शब्दः? पदार्थशब्दः। पदार्थशब्दवाच्यः नाम पदार्थ इति प्रातिपदिकवाच्यः। वाच्यभूताः ये लोकप्रसिद्धानि वस्तूनि सन्ति तन्निष्ठलिङ्गवाचकाः अथवा अवगतं वा? साक्षात् वाच्यன்னு சொல்லக்கூடாது. वाच्य इत्युक्ते इदानीं पदार्थशब्दः वस्तु बोधयति, तादृशवस्तुनिष्ठं पुंस्त्वं न बोधयति। कथं बोधयति इत्युक्ते पुंस्त्वविशिष्टत्वेन वस्तु बोधयति। एवञ्च वाच्य इत्युक्ते केवलं पदार्थशब्दवाच्यं पुंस्त्वम् इति स्यात्, तथा न। एवञ्च पदार्थशब्दवाच्यं च इत्यत्र पदार्थशब्द जात्यादि भेदविनये शब्दः तेषु शब्देषु लिङ्गं यत् तत् स्वाश्रयशब्दवाच्यं तत्तच्छब्दवाच्यं च यारो अर्थं பண்ணலையாடா? பண்ணிருக்காளா? तत्तच्छब्दवाच्यं तत् लिङ्गम् इत्युक्ते तत्तच्छब्दवाच्यनिष्ठम् इत्यर्थः। अथवा साक्षाद्वाच्यत्वं नास्ति। यथा वा घटशब्दः घटव्यक्तिबोधकः, तदानीं घटत्वावच्छिन्न घटव्यक्तिबोधकः इत्युक्ते तादृशघटशब्दवाच्यनिष्ठत्वेन घटत्वं गृह्यते। அது மாதிரி எப்படி எடுத்துக்கணும்? சாட்சாத் புரியுதா உனக்கு? புரியலையா? ஏன் என்ன புரியல? இங்கே இருக்கக்கூடிய சப்தம் என்ன இருக்குன்னா தத்தச்சப்த வாச்சியம்னு இருக்கு இல்லையா? இப்போ பதார்த்த இது பிராதிபதிகம், பதார்த்த இது பிராதிபதிகம் पुल्लिंगं विद्यते। तर्हि तत्तच्छब्द इत्युक्ते पदार्थशब्दवाच्यं। तर्हि पदार्थशब्दस्य पुंस्त्वं वाच्यमिति स्यात्। पदार्थशब्दस्य पुंस्त्वं न, पुंस्त्वविशिष्टवस्तुवाचकः पदार्थशब्दः। एवञ्च तत्तच्छब्दवाच्यं च इत्युक्ते तत्तच्छब्दवाच्यनिष्ठं च। एवञ्च लिंगविशेषावच्छिन्न पदार्थः एव तत्तच्छब्द वाच्यः அப்படின்னு எடுத்துக்கணும். சாட்சாத் இங்கே சப்தம் வந்து லிங்கவாச்சகமாக ஆகாது. புரியலையா? இன்னும் புரியல. ஆமாம், அந்த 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 லிங்கம் ஜாதி நான் பொதுவாக சொல்கிறேன். நீ
நீ வந்து அந்த லிங்கம் தாதிருஷ லிங்க விசிஷ்ட வியக்தியை சொல்லுமே தவிர அந்த லிங்கத்தை இங்கே இல்லைடா. இங்கே இருக்கக்கூடிய அத்திர பங்கி ஏவம் வித்தியதே தத்தத் தத்தத் சப்த நிஷ்டம். அது ரைட்டு. தத்தத் சப்த வாச்சியம் அப்படின்னா சாட்சாத் அந்த சப்த வாச்சியம்னு ஆயிடுதுன்னா பதார்த்த சப்தத்துக்கு பும்ஸ்தோம் அர்த்தம்னு ஆகிடும். வாச்சிய சப்தத்துக்கு அர்த்தம் தான் அர்த்தம். एवञ्च तत्तत् शब्द वाच्यम् इत्युक्ते तत्तत् शब्द वाच्य निष्ठं न वाङ्गिकरणं. तत्तत् शब्द वाच्यः कः पदार्थ शब्द वाच्यः वस्तु तन्निष्ठमेव तत् लिङ्गं. किं लिङ्गं पुंस्त्वम् अर्थनिष्ठमपि शब्दनिष्ठमपि शब्दनिष्ठं यत् लिङ्गं तत् लिङ्गं तत् शब्द वाच्यनिष्ठमपि अर्थं. साक्षात् वाच्यம்னா அந்த சப்தத்துக்கு லிங்கம் அர்த்தம் ஆகிடும். அப்படி எடுத்துக்கூடாது பங்கிக்கு. ஓகே. தமேவ விருத்த தர்மமாதாய தட்டாதி சப்தாக भिद्यन्ते. तमेव विरुद्ध धर्ममादाय इत्युक्ते तटादि शब्दाः किमर्थं भिद्यन्ते? तटः तटी तटम् इत्येवं किमर्थम् एकमेव तटप्रातिपदिकं त्रिषु लिङ्गेषु भिद्यते इति पृष्टे सः वदति तमेव. अत्र तमेव इत्यत्र तत्र पुंस्त्व स्त्री शास्त्रीय पुंस्त्व स्त्रीत्व नपुंसकत्व रूप तमेव नपुंसकत्व रूपं तमेव धर्मम् आदाय तं पुल्लिंग शब्दः. अतः धर्मः इति ग्राह्यः. एवञ्च शास्त्रीयं तमेव धर्मम् इत्यत्र सत्वरजस्तमसाम् अपचयः उपचयः इति तमेव धर्मम् आदाय विरुद्धधर्मम् आदाय. एवञ्च तस्मिन्नेव तटशब्दे सत्वरजस्तमसाम् आधिक्यम् एतत् तावत् विवक्षानुरोधेन भवति. एकस्मिन्नेव शब्दे सत्वरजस्तमसां यदि उपचयः तर्हि तत्र पुंस्त्वं विद्यते. यदि अपचयः तर्हि स्त्रीत्वं. यदि साम्यं तर्हि एवञ्च विवक्षानुरोधेन एतेषां गुणानाम् उपचयादिकं स्वीकर्तव्यं. तदनुरोधेन विरुद्धलिङ्गमपि स्वीकर्तुं शक्यते. परन्तु स्वेच्छया विवक्षा न भवति. विवक्षा अपि शास्त्रनियमिता भवति. किं तत्र नियामकः कः इत्युक्ते शब्दानुशासनमेव. यदि तटशब्दाः त्रिष्वपि लिङ्गेषु प्रयोक्तुम् अर्हः तटशब्दः प्रयोक्तुम् अर्हः इति अस्ति तदानीमेव विवक्षा भवति. इदानीम् अहं तटशब्दं स्त्रियां प्रयोक्तुम् इच्छामि इत्येवं विवक्षा भवति. अवगतं वा? तमेव विरुद्धमादाय तटादिशब्दाः भिद्यन्ते. तर्हि अन्यद् वदति अन्यः कश्चन क्लेशः. तर्हि तटशब्दः त्रिलिङ्गः इति कथं? यतः तटः इति यः शब्दः सः पुंस्त्वस्य आश्रयः. पुंस्त्वम् इति लिङ्गस्य आश्रयः पुल्लिङ्गः सः. तटी इति शब्दः स्त्रीलिङ्गः. तटम् इति शब्दः नपुंसकलिङ्गः. तर्हि लिङ्गं त्रिष्वपि भिद्यते. तत्तल्लिङ्गावच्छिन्नाः ते शब्दाः तानि प्रातिपदिकानि. तर्हि एक एव तटशब्दः नानालिङ्गकः द्विलिङ्गः त्रिलिङ्गः इति अयं कथं व्यवहारः इति पृष्टे तद्वदति. प्रायः अनुपूर्वी समाना विद्यते इति कारणात् वस्तुतः भिन्नभिन्नाः शब्दाः तथापि अनुपूर्वी समाना विद्यते इति कारणात् एकलिङ्गत्वेन अयं कथं वदति इत्युक्ते तटः इत्यत्र विसर्गं त्यक्त्वा यः तटशब्दः विद्यते सः तटी इत्यत्र ई इति त्यक्त्वा एकं तटप्रातिपदिकं विद्यते. तत् तटम् इत्यत्र म इति त्यक्त्वा एकं तट. एतानि त्रीण्यपि प्रातिपदिकानि भिन्नभिन्नानि. किं कारणम् इत्युक्ते अत्र पुंस्त्वम् अत्र स्त्रीत्वं नपुंसकत्वम् इति लिङ्गपरिच्छेदकभेदात् परिच्छिन्नाः एते त्रयः अपि शब्दाः भिन्नभिन्नाः एव वस्तुतः सिद्धान्तरीत्या. परन्तु लोकः किं वदति? एकः तटशब्दः. अहं किं वदामि? तत्र ई अम् विसर्गादिकं त्यक्त्वा अहं वदामि. ई इत्यादिभिः साकं यदि चिन्तयामः तर्हि भेदः विद्यते इति कश्चन वदेत्. तत् त्यक्त्वा वदामि. त्यक्त्वा अपि यदि चिन्तयामः तर्हि भेदः विद्यते. तर्हि समानशब्दः इति कथं व्यवहारः? अनुपूर्वी समाना विद्यते. इदानीं तावत् सम्पूर्ण अनुपूर्वी समाना. त्रिष्वपि त आ ट आ. अवगतं वा? विसर्गादिकं त्यक्त्वा अनुपूर्वी समाना. यद्यपि अनुपूर्वी समाना तथापि तत्र लिङ्गभेदः विद्यते किल, अवच्छेदकभेदः विद्यते किल. तर्हि समानाम् अनुपूर्वीं मनसि निधाय आरोपः क्रियते.
यद्यपि अयं तटशब्दः भिन्नः तर्हि तत् तटशब्दापेक्षया अयम् अभिन्नः इति अभेद आरोपः। अभेद आरोपात् एकस्तटशब्दः नानालिङ्गकः इति व्यवहारः भवतु। तदनन्तरं येषां प्रातिपदिकानां लिङ्गं तावत् नियमितं विद्यते तत्र अस्माकं विवक्षा न भवति। पदार्थपदे पुंस्त्वमेव, व्यक्तिपदे स्त्रीत्वम् इत्युक्ते शब्दे लिङ्गं विद्यते इति निर्दिशति। वस्तुपदे नपुंसकत्वम् एव इति सर्वत्रैव, इत्युक्ते सर्वत्र इत्युक्ते वाच्याः ग्राह्याः। अवगतं वा? पदार्थशब्दः पुल्लिङ्गः इति कारणात् तद्वाच्यः अपि पुल्लिङ्गः। अत एव सर्वोऽपि वाच्याः अयं पदार्थः, इयं व्यक्तिः, इदं वस्तु इति व्यवहारः। तदनन्तरं तटः तटी तटम् इति च उपपद्यते। तटः तटी तटं तावत् यं तत्र नियमः नास्ति। तदनन्तरं तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति पश्वादिशब्दोक्तम्। अत्र वस्तुतः मूलरीत्या यदि पश्यामः तर्हि अन्यथा अन्वयः कर्तव्यः। व्याख्याकारः किं वदति? पश्वादिशब्दोक्तं तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति वदति। पशु इति विद्यते। पशु इति प्रातिपदिकं। न पशु न इत्यत्र नाभावः कदा भवति? आङ्गो नास्त्रियाम्, आङ्गः न अस्त्रियां। स्त्रीलिङ्गभिन्नविषये तावत् तत्र नाभावः भवति। टा इति आङ्गः इति टाङ् इति प्राचीने टा इत्यस्य संज्ञा। एवञ्च टा इत्यस्य न इति आदेशः, न आदेशस्य भावः इति व्यवहारः। नाभावः इत्युक्ते न आदेशः इत्यर्थः। तत्र पशु तच्च लिङ्गम्, तच्च लिङ्गम् इत्यत्र सः किं निर्दिशति? शब्दनिष्ठं लिङ्गं, तच्च शब्दनिष्ठं लिङ्गम् पश्वादिशब्दोक्तं। पशु इति शब्दः तत्प्रातिपदिकनिष्ठं लिङ्गं, तत्प्रातिपदिकवाच्यनिष्ठं च, तत्प्रातिपदिकवाच्यनिष्ठ लिङ्गवाचकं च तत्। அதுவும் இதுதான் சொல்கிறது. புரியுதா? புரிஞ்சுதா உனக்கு? பஷ்வாதி சப்தோக்தம், பஷ்வாதி சப்தனிஷ்டம், பஷ்வாதி சப்த உக்தம். பசு சப்தத்தில் தான் அந்த பும்ஸ்துவமும் இருக்குது, பசு சப்தத்தினுடைய வாச்சியம் இருக்குது பார். அந்த பசு சப்தம் என்ன பண்ணுறது? பும்ஸ்துவ விசிஷ்டமான பசு சப்தமானது பும்ஸ்துவ விசிஷ்டமான பசு பதார்த்தத்தை போதனம் பண்ணுறது. அப்போ அந்த பதார்த்த நிஷ்டமான பும்ஸ்துவமும் இந்த பிராதிபதிக வாச்சியமாக தான் ஆயிடுது. तच्च लिंगम पश्वादि शब्दोक्तम लिंगम अर्थ परिच्छेदकत्वेन अन्वेति. अर्थ इत्युक्ते स्ववाच्यार्थ परिच्छेदकत्वेन, அதுதான் சொல்ல வந்தேன். स्ववाच्यत्वेन अन्वेतिன்னு சொன்னா பசு சப்தத்துக்கு பும்ஸ்தம் அர்த்தம்னு ஆயிடும். अर्थ परिच्छेदकत्वेन अन्वेतिना परिच्छेदक तत्र परिच्छेदक वाचकः, परिच्छेदकस्यापि वाचकः. तर्हि पशुशब्दः न केवलं पशुवाचकः, पुंस्त्वविशिष्टपशुवाचकः. एवञ्च पुंस्त्वविशिष्टपशुशब्दः, पशु इति प्रातिपदिकं, पुंस्त्वविशिष्टपशुपदार्थं बोधयति. तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति पश्वादिशब्दोक्तम्. அது சொல்லிட்டார். எதுக்கு நீங்க இதை சொல்றீங்கன்னு கேட்டா, पशुः स्त्रियां नास्ति इति पशुना इत्यादि विधिः न छाग्यादीन् अंगत्वेन प्रयोजयति इति विभावनीयम्. किमर्थं वदति? पशुना यजेत इति विद्यते. अस्य इदानीं संशयः. इदानीं किं जातं? लिंगं द्विविधम् इति एकः विषयः. लौकिकं शास्त्रीयम् इति. शास्त्रीयं लौकिकम् इति एतदुभयम् अर्थे भवति. शब्दे तावत् शास्त्रीयमेव भवति. शब्दनिष्ठशास्त्रीयलिङ्गम् अर्थनिष्ठलौकिकलिङ्गापेक्षया विरुद्धं भवितुमर्हति. अर्थनिष्ठं लौकिकं लिङ्गं त्यक्त्वा अपि तं पदार्थं स्वीकर्तुं वयं शक्नुमः.
कुत्र अस्माभिः अनुभूतम् इत्युक्ते मित्रम् अथवा कलत्रमिति स्वीक्रियताम्। तत्र वस्तुतः लौकिकं किं विद्यते, स्त्रीत्वं विद्यते, परन्तु कलत्र इति शब्दः नपुंसकत्वेन विवक्षितः इति कारणात् तादृशकलत्रशब्दवाच्य पत्नीनिष्ठं स्त्रीत्वं त्यक्त्वा तद्विरुद्धं नपुंसकत्वं स्वीकृत्य तादृशनपुंसकत्वविशिष्टत्वेन सा एव पत्नी स्वीकृता, स एव पदार्थः स्वीकृतः। पदार्थः तावत् न त्यक्तः, परन्तु पदार्थनिष्ठधर्मः त्यक्तः। धर्मः त्यक्तः इत्यत्रापि वाच्यकोटौ एव त्यागः, परन्तु यदा पत्नी आगच्छति तदानीं स्त्रीत्वेन साकमेव सा आगच्छति। इदानीं कलत्रशब्देन अहं निर्दिष्टः, अतः अहं तावत् पत्नीत्वम् इत्युक्ते स्त्रीत्वं त्यक्त्वा अहं नपुंसकत्वेन विशिष्टत्वेन तत्र गच्छामि इति सा तथा इच्छति वा, करोति वा, कर्तुं शक्नोति वा, तथा न। एवं च நீ என்ன வேணா சொல்லிக்கோ, ஆனால் व्यवहारः शब्दानुरोधेन व्यवहारः किमपि कथञ्चित् क्रियतां, परन्तु अर्थगतः धर्मः न त्यज्यते। तादृशधर्मविशिष्टत्वेन सह तस्य पदार्थस्य तत्र अन्वयः भवति। एवं कुत्र अस्माभिः अनुभूतं, कलत्र इत्यत्र अनुभूतं। तद्वदेव पशुना इति विद्यते किल। पशुना इत्यत्र पशु इति प्रातिपदिकेन पुंस्त्वमपि निर्देष्टुं शक्यते, तत्र पुंस्त्वविशिष्टपशुपदार्थः अपि निर्देष्टुं शक्यते, स्त्रीत्वविशिष्टपशुपदार्थः नपुंसकत्वविशिष्टपशुपदार्थः अपि स्वीकर्तुं शक्यते इति विचारे आगते अस्माकं संशयः। विचारे आगते कलत्रशब्दविषये तावत् तटशब्दविषये तावत् तट इति प्रातिपदिकं त्रिष्वपि लिङ्गेषु भवति इति विद्यते। एवं च त्रयाणां लिङ्गानाम् एकाधिकत्रयाणां लिङ्गानां सम्भवात् अनेकेषां लिङ्गानां मध्ये अन्यतमं लिङ्गम् अथवा अन्यतरत् लिङ्गं स्वीकर्तुं वयं शक्नुमः। पशुशब्दः तादृशः विद्यते वा? पशुशब्दः अपि नानालिङ्गविशिष्टः, नाना इत्युक्ते एकाधिकलिङ्गविशिष्टः इति यदि किञ्चित् प्रमाणं स्यात् तदानीं वयं तावत् अस्मिन् सन्दर्भे पशुशब्दः पुल्लिङ्गे अस्ति, नपुंसकलिङ्गे अस्ति, स्त्रीलिङ्गे अस्ति इति निर्णेतुं शक्नुमः। पशु इति प्रातिपदिकं तत्तावत् नेतलिङ्गं विद्यते अथवा अनेकलिङ्गं विद्यते इति प्रश्नः विद्यते। इदानीं सः वदति पशुना इति वेदे अस्ति, ना इति नाभावः, ना आदेशः कदा भवति? पुल्लिङ्गे भवति, अथवा स्त्रीत्वभिन्नलिङ्गे आङ्गः न अस्त्रियाम् इति भवति। तर्हि स्त्रीत्वलिङ्गभिन्ने नाभावः आगतः इति स्वीक्रियताम्। तच्च स्त्रीत्वलिङ्गं भिन्नं किं रूपं? पुंस्त्वरूपम् अथवा नपुंसकत्वरूपं। तादृशपुंस्त्वरूपं लिङ्गम् अथवा नपुंसकत्वरूपं लिङ्गं पशु शब्दे स्वीक्रियताम्। अवगतं वा? पशु इति शब्दे स्वीक्रियताम्। तादृशपशुशब्दनिष्ठं लिङ्गं विद्यते, पुंस्त्वरूपम् अथवा नपुंसकत्वरूपं, तच्च शास्त्रीयं विद्यते, शास्त्रीयमेव सम्भवति। एवं तच्छब्दनिष्ठम् अस्त्रीत्वम् आदाय नाभावः कृतः पशुना इति। पशुशब्दवाच्यः यः पदार्थः तत्रापि किं लिङ्गं स्वीकर्तव्यम्? इदानीं स्त्रीत्वभिन्नं लिङ्गं स्वीकर्तव्यं, परन्तु तस्मिन् पदार्थे स्त्रीत्वं विद्यते, लौकिकं स्त्रीत्वं विद्यते इति स्वीकुरु। यतः सः पदार्थः छागी, स्त्रीत्वविशिष्टपदार्थः, तर्हि तादृशछागीरूपपदार्थः स्वीकर्तुं न शक्यते इति न। यथा वा त्वया कलत्रविषये तन्निष्ठं लौकिकं स्त्रीत्वं त्यक्त्वा शास्त्रीयं लिङ्गं, शास्त्रीयं स्त्रीत्वं विद्यते इति स्वीकृत्य, शास्त्रीयं नपुंसकत्वं विद्यते इति स्वीकृत्य व्यवहारः कृतः, तद्वत् प्रकृतेपि छागी इति स्त्रीव्यक्तिः अस्तु नाम, तथापि पशुना इति अयं शब्दः पुल्लिङ्गः आदृतः। तच्च लिङ्गं पुल्लिङ्गम् अथवा स्त्रीलिङ्गम् आदृतं,
तच्च लिङ्गं तावत् शास्त्रीयमेव भवति। तादृशशास्त्रीयमेव एतत् शब्दवाच्यार्थगतम् इति स्वीकुर्मः तर्हि तस्यां लौकिकं स्त्रीत्वं त्यक्त्वा शास्त्रीयं पुंस्त्वम् अथवा नपुंसकत्वं स्वीकृत्य तादृश पुंस्त्वलिङ्गविशिष्टः स्त्रीव्यक्तिः अपि गृह्यतां नाम तत्र क्लेशः नास्ति किल। तर्हि किं भवति, पशुना यजेते इत्यत्र तस्मिन् यागे स्त्रीव्यक्तेः अपि ग्रहणे दोषः नास्ति इति भवति। तथा एवं यदि वैयाकरणैः विचारः क्रियते तर्हि एवं निर्णयं स्वीकर्तुं शक्नुमः वा मीमांसायामपि यागादिषु अपि इति पृच्छति। तदानीं वदति पशुः स्त्रियां नास्ति इति। इत्युक्ते पशुना इत्यादि विधिः न छाग्यादीन् अंगत्वेन प्रयोजयति। पशुना यजेत इत्यत्र अयं विधिः छाग्यादीन् इत्युक्ते तत्र छागी इत्यादि स्त्रीत्वविशिष्ट पदार्थान् अथवा केनापि प्रकारेण नपुंसकत्वं विद्यते इति तादृशपदार्थान् स्त्रीत्वमेव स्वीक्रियतां। स्त्रीत्वविशिष्ट छाग्यादिपदार्थान् न प्रयोजयति, यागाङ्गत्वेन न बोधयति। किं कारणं? पशुशब्दः स्त्रियां नास्ति। तद् जानामि भोः, पशुशब्दः स्त्रियां नास्ति इत्युक्ते तत्र पशु इति प्रातिपदिकं स्त्रियां नास्ति इति तव अभिप्रायः वा, अथवा पशुना इत्यत्र विद्यमान पशुप्रातिपदिकं विशिष्य पशुना इत्यत्र श्रूयमानं पशुप्रातिपदिकं स्त्रियां नास्ति इति अभिप्रायः वा अस्याः पङ्क्तेः? इत्युक्ते पशुना इत्यत्र विद्यमान पशुप्रातिपदिकं स्त्रियां नास्ति। कथं जानासि? ना इति विद्यते, नाभावः कदा भवति इत्युक्ते अस्त्रियामेव भवति। एवञ्च ना इति प्रत्ययप्रयोगात् अत्र श्रूयमानः पशुशब्दः स्त्रियां नास्ति। स्त्रियां नास्ति इत्युक्ते तत्र स्त्रीत्वभिन्नलिङ्गविशिष्टपशुव्यक्तिः। तच्च स्त्रीत्वभिन्नलिङ्गं शास्त्रीयमेव किल, इदानीं शास्त्रीयमेव। तर्हि तादृशपूर्वोक्तवत् पुनः एनां पङ्क्तिम् अतिरिच्य उपरि गन्तव्यं। पशुः स्त्रियां नास्ति इति हेतोः कुत्र? पशुना इत्यत्र श्रूयमान पशु इति प्रातिपदिकं स्त्रियां नास्ति। कथं ज्ञायते? न इत्यादेशेन इत्यादि विधिः छाग्यादीन् न अङ्गत्वेन प्रयोजयति इति विभावनीयम् इति प्रथमं सामान्यम् उत्तरं ददाति। सामान्यप्रश्नः कः? इतः पूर्वं मया उक्तः। कः उक्तः? तत्र यदि तावत् अर्थगतं लौकिकं लिङ्गम् अनपेक्ष्य शास्त्रीयं लिङ्गमेव आदाय सर्वोपि व्यवहारः प्रचलति, सर्वोपि व्यवहारः कर्तुं शक्यः, तर्हि पशुना यजेते इत्यत्रापि तादृशपशुपदार्थनिष्ठस्त्रीत्वं विहाय अपि शास्त्रीयं पुंस्त्वमादाय, पुंस्त्वम् इत्युक्ते अस्त्रीत्वं, स्त्रीभिन्नत्वम् आदाय छाग्यादीनामपि यागे प्रयोगः भवति किल इति सामान्यतया प्रश्नः। तस्य सामान्यतया उत्तरं किम् इत्युक्ते तत्र न इति विद्यते इति कारणात् अयं शब्दः स्त्रियां नास्ति इति। तदनन्तरं सः पुनः मया प्रश्नः अन्यथा पृष्टः, त्वया उत्तरम् अन्यथा उच्यते, तद्वदति न च व्यक्त्यादिशब्दोक्तलिङ्गस्य इव पश्वादिशब्दोक्तस्यापि साधारण्यं भवतु। इत्युक्ते व्यक्तिशब्दः, मया तावत् कलत्रम् इति शब्दः स्वीकृतः, व्यक्ति इति शब्दं स्वीकरोति। इदानीं तत् पश्यतु, व्यक्तिशब्दः नित्यस्त्रीलिङ्गः इति अस्माकं नियमः विद्यते। स्त्रियां तिन् इत्यादि नियमः विद्यते लिङ्गानुशासन व्याकरणसूत्रादिबलात्। इदं प्रातिपदिकं स्त्रीलिङ्गे एव प्रयोक्तव्यम्। तर्हि व्यक्तिशब्दनिष्ठं किं विद्यते? स्त्रीत्वं। स्त्रीत्वविशिष्टव्यक्तिप्रातिपदिकवाच्यं यत् विद्यते तद्गतं लिङ्गं किं रूपं भवेत्? स्त्रीत्वरूपमेव भवेत्। परन्तु पुरतः विद्यमानः देवदत्तः इति कश्चन पुरुषः,
तत्र किं विद्यते पुंस्त्वं विद्यते तच्च किं पुंस्त्वं लौकिकं पुंस्त्वं विद्यते शब्दवाच्यार्थगतं लिङ्गं किम् इत्युक्ते शब्देन विवक्षितं लिङ्गं किम् इति पृष्टे किं स्त्रीत्वं तत्र वयं किं कुर्मः लौकिकं लिङ्गं त्यक्त्वा तदनादृत्य शास्त्रीयं लिङ्गम् आदृत्य कार्यं कुर्मः परन्तु स च वाच्यः कथमस्ति लौकिकलिङ्गविशिष्टः अस्ति देवदत्तं निर्दिश्य इयं व्यक्तिः आगच्छति इत्युक्ते आगमनक्रियायां पुंस्त्वविशिष्टदेवदत्तस्य अन्वयः विद्यते किल सः इदानीं व्यक्तिशब्दः प्रयुक्तः शास्त्रीयस्त्रीलिङ्गविशिष्टः अतः अहमपि मन्निष्ठं लौकिकं पुंस्त्वं त्यक्त्वा गच्छामि इति नास्ति कार्य अन्वयः अस्ति तद्वत् तत्र यथा वा साधारण्यम् इत्युक्ते तच्च लिङ्गम् इत्युक्ते वाच्यनिष्ठं स्त्रीलिङ्गं लौकिकलिङ्गविशिष्टेषु सर्वेषु अपि पदार्थेषु विद्यते व्यक्तिशब्देन देवदत्तः अपि निर्दिश्यतां देवदत्ता अपि निर्दिश्यतां तत्र उपलम् अपि किञ्चित् कोष्ठमपि किञ्चित् निर्दिश्य किमपि तद्गतं लौकिकं लिङ्गम् अनादृत्य सर्वमपि पदार्थं वयं स्वीकुर्मः तद्वत् अत्र न भवति वा इत्युक्ते इतः पूर्वं पशु इति शब्दः सः शब्दः अत्र विद्यमानः पशुशब्दः तावत् किमित्युक्तं त्वया न इति नाभावम् आदाय इदं पशुप्रातिपदिकम् अस्त्रीविषयकम् इति अस्त्रीलिङ्गकम् इति त्वया उक्तं तन्न व्यक्तिशब्दविषये या कथा सा कथा पशुशब्दविषये अपि क्रियताम् इत्युक्ते अयम् अभिप्रायः तत्र व्यक्तिः इत्यत्र वाच्यगतं व्यक्ति நிறைய சொல்ல வேண்டியது சொன்னதே திருப்பி சொல்ல வேண்டியதாக இருக்குல்ல व्यक्ति शब्द वाच्यार्थनिष्ठं स्त्रीत्वं यथा वा शास्त्रीयम् आद्रियते लौकिकं त्यज्यते तथापि केनापि प्रकारेण लौकिकलिङ्गविशिष्टः एव पदार्थः एव कार्ये अन्वेति तद्वत् अत्रापि यद्यपि न इति पुंस्त्वं विद्यते तच्च पुंस्त्वं किमिति शास्त्रीयं स्वीक्रियताम् एवञ्च पशुशब्दवाच्यार्थनिष्ठं शास्त्रीयं स्त्रीत्वं तादृशवाच्यार्थगतलिङ्गविरुद्धमपि स्वीकर्तुं शक्यते एवञ्च कर्तुं शक्यते किल इति पृच्छति तदानीं वदति नो न पशुशब्दस्य व्यक्तिशब्दस्य च सर्वथा साम्यं नास्ति इदानीं व्यक्तिशब्दः स्त्रीलिङ्गः एव इति नियमः विद्यते तथा पशुशब्दः नित्यपुल्लिङ्गः एव इति प्रमाणं नास्ति इत्युक्ते पशुशब्दः नानालिङ्गकः भवितुमर्हति प्रकृते पुल्लिङ्गः इति न इत्यनेन निर्धार्यते अवगतं वा अतः तर्हि किं वक्तुं सः इच्छति यत् प्रातिपदिकं यस्य प्रातिपदिकस्य लिङ्गं तावत् प्रातिपदिकस्य अर्थस्य न यस्य प्रातिपदिकस्य लिङ्गं तावत् निर्णीतं विद्यते नियतं विद्यते तादृशप्रातिपदिकविषये एव शास्त्रीयं लिङ्गं सर्वथा शब्दविषये शास्त्रीयमेव तत्र चिन्ता मास्तु अदं मोदल्लै ना सोन्न सर्वदा शब्देषु किं लिङ्गं सम्भवति शास्त्रीयमेव भवति शास्त्रीयमेव लौकिकलिङ्गं परन्तु शास्त्रीयलिङ्गस्य लौकिकलिङ्गेन सह समन्वयः भवति कदा यदा तावत् उभयत्र पुंस्त्वं विद्यते राम इति शब्दः पुल्लिङ्गः राम इति शब्देपि पुंस्त्वं विद्यते तच्च पुंस्त्वं किं रूपं सत्वरजस्तमोगुणानाम् आधिक्यरूपं विद्यते राम इति शब्द वाच्यार्थः तद्गतं लिङ्गं किम् इति पृष्टे तत्र स्वतः एव लौकिकं पुंस्त्वं विद्यते शब्दरीत्या यदि पश्यामः तर्हि शास्त्रीयं लिङ्गं पुंस्त्वम् अङ्गीकर्तव्यम् उभयोः अपि पुंस्त्वयोः समन्वयः भवति यदि विरोधः भवति तर्हि तावत् लौकिकं लिङ्गं त्यज्यते किमर्थं लौकिकं त्यज्यते शब्दस्य प्रधानत्वात् इति एवम् अस्माकम् एवञ्च येषां शब्दानां विषये तावत् लिङ्गं नियतं विद्यते इत्युक्ते यद् अर्थः
कोऽपि अस्तु, परन्तु इदमेव लिङ्गं यदि निर्णयः तर्हि तस्य लिङ्गस्य अर्थगतलौकिकलिङ्गस्य च विरोधे सत्येव किं लौकिकस्य त्यागः। यस्य शब्दस्य लिङ्गं तावत् नियतं नास्ति तत्र वयं किं कुर्मः, लौकिकलिङ्गापेक्षया एव शब्दस्य प्रयोगमपि कुर्मः वयं। तटशब्दविषये तावत् पश्यतु, इदानीम् अज इति विद्यते, तत् स्वीकुर्मः। तट इति शब्दः तावत्, तट इति शब्दस्य प्रातिपदिकस्य लिङ्गं तावत् नियतं नास्ति, किञ्च तदर्थे तावत् लौकिकं लिङ्गं न सम्भवति इति कारणात् तत्र शास्त्रीयं लिङ्गं स्वीकुर्मः। कलत्रशब्दविषये तावत् कलत्रशब्दनिष्ठलिङ्गं तावत् नियतं विद्यते, तदर्थे यत् लिङ्गं विद्यते तत् अस्य शब्दवाच्यलिङ्गस्य विरुद्धं विद्यते इति तत् त्यज्यते। रामः इत्यत्र तावत् शब्दे शास्त्रीयं लिङ्गमेव, तत् शब्दवाच्यगतं लिङ्गं पुंस्त्वं लौकिकं, एतत् शब्दवाच्यनिष्ठ शास्त्रीयरीत्यापि पुंस्त्वमेव विद्यते, लौकिकमपि पुंस्त्वमेव विद्यते इति कारणात् उभयोः किं समवायः भवति उभयोः। अन्यत्र कुत्र तत्र अजशब्दं स्वीकुरु। अज इति तावत् सः शब्दः नियतलिङ्गः नास्ति, सः पुल्लिङ्गेपि सम्भवति स्त्रियामपि सम्भवति। तत्र वयं किं कुर्मः, अर्थानुरोधेन एव शब्दे लिङ्गं स्वीकर्तव्यं। पुरतः वाच्यपदार्थः यदि स्त्रीरूपः विद्यते, पश्यतु, वाच्यपदार्थः स्त्रीत्वविशिष्टः पदार्थः, तस्य वाचकशब्दः प्रयोक्तव्यः। अस्यामवस्थायाम् अज इति शब्दस्य पुंस्त्वं स्त्रीत्वम् इति लिङ्गद्वयं विद्यते, शब्दे तावत् पुंस्त्वमेव सम्भवति। अहम् एतत् प्रातिपदिकं पुंस्त्वविशिष्टत्वेन स्वीकरोमि इति न कर्तव्यम्। इत्युक्ते किं भवति अन्यत्र व्यक्त्यादिशब्दविषये यथा त्यागः, तादृशत्यागः अत्र सम्भवति। तत्र यथा वा व्यक्तिशब्देन देवदत्तः निर्दिष्टः, तदानीं देवदत्तगता पुंस्त्वं त्यक्तं, तदनादृत्य शास्त्रीयं पुंस्त्वं स्वीकृतं, तद्वद् अत्रापि अजशब्दः पुल्लिङ्गेपि प्रयोक्तुं शक्यः स्त्रियामपि इति कारणात् इदानीं मया स्वेच्छया पुल्लिङ्गे प्रयुज्यते इत्युक्ते अजः इति स्यात्। तर्हि शब्दे लौकिकं, शब्दे शास्त्रीयं पुंस्त्वं, तद्वाच्यनिष्ठमपि पुंस्त्वं स्यात्। तर्हि वस्तुतः तद्वाच्य समवेतं लिङ्गं किं स्त्रीत्वं विशिष्ट, तस्य त्यागः कर्तव्यः। सः किं वदति, पश्यतु, यत्र गत्यन्तरं नास्ति तदानीं वयम् एवं कुर्मः। अत्र गतिः अस्ति, किम् अस्ति, वाच्यनिष्ठलिङ्गानुरोधेन शब्दस्य प्रयोगः कर्तुं शक्यः। तर्हि एतादृश सन्दर्भे किं तत्र स्त्रीपदार्थवाच्यत्वेन कः शब्दः ग्राह्यः, स्त्रीलिङ्गः एव शब्दः ग्राह्यः। प्रकृते पश्यतु, इदानीं सः किम् एवमेव सः पृच्छति, पशुना इति प्रयुक्तं, एवञ्च पशुना इति निद्रा आगच्छति, पशुना इति नाभावः अस्ति, नाभावः पुंसि एव अस्ति। तर्हि पशुशब्दवाच्यार्थगतं स्त्रीत्वं त्यक्त्वा लौकिक शास्त्रीय स्त्रीत्वविशिष्टत्वेन, शास्त्रीय पुंस्त्वविशिष्टेन सः पदार्थः गृह्यताम्। यथा वा अन्यत्र इति कुत्र कृतम् अस्माभिः, कलत्रम् इत्यादि, तद्वद् कर्तुं शक्यते किल इति पृच्छति। तदानीं वदति, व्यक्तिशब्दस्य नित्यस्त्रीलिङ्गत्वेन तथा सम्भवेपि पशुशब्दस्य नित्यपुंस्त्वे प्रमाणाभावात्। इत्युक्ते पशुशब्दः पुल्लिङ्गः एव इति यदि किञ्चित् प्रमाणं स्यात् तदानीं वयं तदुक्तरीत्या कर्तुं शक्नुमः। का रीतिः इत्युक्ते, उकारान्तः पुल्लिङ्गः पशुशब्दः, नित्यपुल्लिङ्गः पशुशब्दः, नित्यस्त्रीलिङ्गः यथा वा व्यक्तिशब्दः, तर्हि तद्वत् नित्यपुल्लिङ्गः पशुशब्दः, शब्दस्य पुल्लिङ्गत्वात् नाभावः। एवञ्च अर्थगतं लिङ्गं लौकिकम् अनादृत्य शब्दस्य प्राधान्यात् पुल्लिङ्ग पशुशब्द
वाच्यार्थगत लिंगमपि कथं स्वीकर्तव्यं पुल्लिंगत्वेन एव पुल्लिंगत्वेन एव स्वीकर्तव्यं तच्च लिंगं तत्र न संभवति इति कारणात् शास्त्रीयं स्वीकर्तव्यं लौकिकं तद्विरुद्धं दृष्ट्वा तत् त्याज्यं तर्हि किं फलम् आयाति पशुना यजेति इत्यत्र छाग्यादीनामपि ग्रहणं सम्भवति इति प्रष्टुः आकांक्षा विद्यते विवक्षा विद्यते तदानीं वदति व्यक्तिशब्दविषये तावत् नित्यस्त्रीत्वं विद्यते नियमितं विद्यते पशुशब्देपि यदि एवं नियमः विद्यते तर्हि त्वदुक्तविचारं स्वीकर्तुं शक्नुमः पशुशब्दविषये पशुशब्दः नित्यपुल्लिङ्गः इति नास्ति इति कारणात् नित्यपुल्लिङ्गः नास्ति इति कारणात् इत्युक्ते तत्र स्त्रीलिङ्गस्य पशुशब्दस्यापि सम्भवः अस्ति स्त्रीलिङ्गपशुशब्दस्यापि स्त्रीलिङ्गं पशुशब्दमपि प्रयोक्तुं शक्नोति वेदः स्त्रीलिङ्गं पशुशब्दमपि प्रयोक्तुं शक्नोति पुल्लिङ्गं पशुशब्दमपि प्रयोक्तुं शक्नोति व्यक्तिशब्दविषये तावत् व्यक्तिशब्दं प्रयोक्तुं न शक्नोति मनुष्यः वा भवतु वेदः वा भवतु पशुशब्दविषये तावत् स्वेच्छया वेदः पशुशब्दलिङ्गस्य पशुशब्दः पुंसि एव इति नियमः नास्ति इति कारणात् वेदः किं कर्तुं शक्नोति पशुशब्दं पुल्लिङ्गेपि प्रयोक्तुं शक्नोति स्त्रीलिङ्गेपि प्रयोक्तुं शक्नोति तादृशसन्दर्भे स्त्रीलिङ्गं त्यक्त्वा पशुना इति पुंसि प्रयुङ्क्ते इत्युक्ते तत्र कः अभिप्रायः तत्र वस्तुगतं लिङ्गं वाच्यगतं लौकिकं लिङ्गमेव मनसि आदाय वेदः शब्दमपि पुल्लिङ्गं शब्दं स्वीकरोति न तु स्त्रीलिङ्गशब्दं तत् कथं ज्ञायते न इत्यनेन ज्ञायते अतः व्यक्तिशब्दविषये यः विचारः सः विचारः पशुशब्दविषये न सङ्गच्छते व्यक्तिशब्दस्य नित्यस्त्रीलिङ्गत्वेन तथा सम्भवेपि पशुशब्दस्य नित्यपुल्लिङ्गत्वे प्रमाणं नास्ति तदनन्तरं सः वदति न सर्वत्र पशुना इत्येव दृश्यते पशुना पशुभिः तदनन्तरं तावत् पशवे इत्येवं रीत्या एव प्रयोगाः पुंसि एव प्रयोगाः दृश्यन्ते अतः पशुशब्दः नित्यपुल्लिङ्गः इति स्वीकुर्मः नित्यपुल्लिङ्गे इति இங்கே அவன் ரெண்டு விளையாடுறான் அவன் ஒன்று சப்தகத லிங்கத்தை அர்த்தத்தில் ஸ்வீகாரம் பண்ணிட்டு அர்த்தகதமான லிங்கத்தை தியாகம் பண்ணாலும் கிரகணம் பண்ணும்போது ஸ்திரீத்துவ விசிஷ்ட வியக்தியை வாங்கிக்கலாம் அவுட் ஆஃப் தி ரூட் உள்ள வந்துடலாம் எனக்கு என்ன சௌகரியம்னா ஆண் ஆடு மட்டும் இல்லாமல் பெண் ஆடெல்லாம் கூட யாகத்தில் வச்சுக்கலாம் சப்த ரீதியாக பார்த்தா சாஸ்திரிய ரீதியாக பார்த்தா அது பும்ஸ்துவ விசிஷ்டம் வஸ்துதா லௌகிக ரீதியாக பார்த்தா ஸ்திரீத்துவ விசிஷ்டம் எனக்கு வேலையாகும் அப்படின்னு அவன் நினைக்கிறான் ஓகே இதுதான் அதோட காரணம் ஓகே வேற எங்கேயா வந்துட போதும் सः वदति सर्वत्र पशुना इत्येवं रीत्या पुल्लिङ्गशब्दाः एव दृश्यन्ते अतः पशुशब्दः नित्यपुल्लिङ्गः एव अतः पूर्वोक्तव्यक्तिशब्दविषये नित्यस्त्रीलिङ्गविषये ये विचाराः ते सर्वेपि अत्रापि प्रवर्तन्ते इति पृष्टे वदति न सर्वत्र पुल्लिङ्गपशुशब्दस्य एव प्रयोगः इति नास्ति यदि सर्वत्र पुल्लिङ्गः एव पशुशब्दः इति त्वया उच्यते तर्हि सर्वत्र पशुना इति नाभावविशिष्टत्वेन शब्दः श्रूयेत तथा न कुत्र पश्वा इति वेदे विद्यते पश्वा इति नाभावः न श्रूयते यदि नाभाव अभावे तर्हि सः शब्दः स्त्रीत्वविशिष्टः एवञ्च उभयलिङ्गकः इति ज्ञायते उभयलिङ्गविषये यदि विशिष्य पुंस्त्वप्रत्ययः प्रयुज्यते तर्हि किमर्थं पुल्लिङ्गे तत्प्रातिपदिकं प्रयुज्यते इति प्रश्ने अर्थानुरोधेन प्रयुज्यते इत्येव वक्तव्यम् अर्थानुरोधेन प्रयुज्यते इत्युक्ते अर्थगतलौकिकं लिङ्गं तत्र विवक्षितम् इति न त्याज्यमिति तर्हि स्त्रीत्वविशिष्टछागी न ग्राह्या पश्वा न तायुं गुहा च तन्तम् इति पश्वा इति पश्वे नृभ्यो तत्र पश्वे इति पुल्लिङ्गे किं स्यात् पशवे इति स्यात् पश्वे नृभ्यो यथा गवे इत्यादि वेदे दर्शनात्
पशु इति प्रातिपदिकं तावत् नित्यपुल्लिङ्गम् इति नास्ति। पशुना इत्यत्र पुंस्त्वं श्रूयते, पश्वे इत्यादिषु स्त्रीत्वं श्रूयते इति कारणात् उभयलिङ्गं तत् प्रातिपदिकम्। उभयलिङ्गविषये अर्थानुरोधेन एव लिङ्गं ग्राह्यम्। अर्थानुरोधेन लिङ्गम् यदि गृह्यते तर्हि अर्थानुरोधेन शब्दे पुंस्त्वं गृह्यते। तच्च पुंस्त्वं किं रूपं? शास्त्रीयरूपं। तद्वाच्यार्थगतं लिङ्गं शास्त्रीयमपि गृह्यतां, लौकिकमपि न त्यज्यतां, तदपि गृह्यतां। तर्हि लौकिकं पुंस्त्वेन तद्वत् शास्त्रीयपुंस्त्वेन च विशिष्टः एव पशुवाच्यः पदार्थः ग्राह्यः। तर्हि छाग्यादयः न ग्राह्याः इति। मीमांसायाम् अन्यः किञ्च ननु एतत् सर्वं तदनन्तरं कः ननु वैदिकप्रयोगं दृष्ट्वा पश्वे इति त्वया प्रयुक्तं, तर्हि तत्र विद्यमान पशुशब्दः वेदे स्त्रियामेव प्रयुक्तः। पश्वा इति स्त्रियामेव प्रयुक्तः इति तादृशनिर्णयः मास्तु। वेदे तावत् प्रयोगः यथा छन्दसि बहुलम् इति सर्वत्र विद्यते। तर्हि यथा तत्र यथेच्छं वेदे प्रयोगाः भवितुमर्हन्ति। तर्हि तत्रापि पश्वा इति शब्दः पुल्लिङ्गः एव, तत्र नाभावः अवश्यं स्यात्, परन्तु नाभावं त्यक्त्वा वेदे प्रयोगः दृश्यते इत्यपि तत्र उपपादयितुं शक्नुमः। अतः वैदिकप्रयोगः न गृह्यताम् इति चेत् तदानीं वदति न मीमांसायामपि एवमेव निर्णयः कृतः। मीमांसायां चतुर्थे पशुना यजेते इत्यत्र एकत्वपुंस्त्वयोः विवक्षितत्वात् इति विद्यते। एकत्वपुंस्त्वयोः विवक्षा कदा पश्यतु, यदा तावत् द्वयोः पदार्थयोः विवक्षायां विषयत्वं तदानीम् अन्यपदार्थस्य ग्रहणं सम्भवति। इदानीम् एक एव पदार्थः, तदानीं विवक्षायाः इत्यस्य वार्ता एव नास्ति। अहं तावत् व्यक्तिशब्दं स्त्रियां प्रयोक्तुं विवक्षामि, भवति वा? स्त्रियामेव सः प्रयोक्तव्यः, तर्हि विवक्षा कथं? यदा विकल्पः तदानीमेव खलु इच्छा भवति। इदानीम् इदमेव प्रयोक्तव्यम् इत्युक्ते कथं वा विकल्पः? परन्तु मीमांसायां किमस्ति? एकत्वस्य पुंस्त्वस्य च विवक्षा इति विद्यते। तर्हि किं ज्ञायते? पशुशब्दस्य नानालिङ्गत्वम् अङ्गीकृत्य, इत्युक्ते द्विलिङ्गत्वम् अङ्गीकृत्य तयोः द्वयोः लिङ्गयोः मध्ये पुंस्त्वं मनसि निधाय एव पशुना इति नाभावं कृतवान् इति तैः कृतम्। एवञ्च मीमांसा विचारमपि अङ्गीकृत्य यदि पश्यामः तर्हि पशुशब्दस्य नित्यपुंस्त्वे प्रमाणं नास्त्येव। किञ्च तेषां सिद्धान्तानुरोधेन अस्माभिरपि सिद्धान्तः कर्तव्यः, तत्र उपयोगः। यतः वेदार्थनिर्णयं कर्तुमेव सर्वाण्यपि शास्त्राणि प्रवृत्तानि। वेदार्थनिर्णये तावत् एवं याज्ञिकप्रयोगार्थनिर्णये मीमांसा बद्धकङ्कणा विद्यते। तत्र तावत् किं वक्तव्यं? तत्र पुंस्त्वं स्वीकर्तव्यम् इत्युक्ते तदनुरोधेन अस्माभिः उपायः प्रदर्शनीयः। तर्हि किञ्च प्रमाणमपि नास्ति। तदपि किं प्रमाणं नास्ति? पशुशब्दस्य नित्यपुंस्त्वे प्रमाणं नास्ति। अवगतं वा? अतः तत्र पशुना इत्यत्र ना इत्यनेन यत् पुंस्त्वं स्वीकृतं तादृशपुंस्त्वं शब्दनिष्ठं यद्यपि शास्त्रीयं, तद्वाच्यनिष्ठं लौकिकं विद्यते, तस्य अपरित्यागेन सः वाच्यपदार्थः ग्राह्यः। मीमांसायां चतुर्थे पशुना यजेते इत्यत्र ऐकत्वपुंस्त्वयोः विवक्षितत्वात् नानेकपशुभिः पशुस्त्रिया वा यागः इति प्रतिपादितत्वाच्च। तदनन्तरं एतादृशप्रमाणानि आधारीकृत्य एव अस्माभिः मीमांसकैः उक्तमिति कृत्वा त्वया एवं निर्णीयते वा इत्युक्ते यत् प्रमाणत्वेन स्वीक्रियते तत् अत्यन्तं सबलमिति न वक्तुं शक्नुमः। वेदे पश्वे इति प्रयुज्यते, तदानीं सः छान्दसप्रयोगः इति स्यात्। पुंसि छान्दसप्रयोगः भवितुमर्हति। मीमांसाशास्त्रे निर्णीतम् इति तत् किमर्थम् इति पृच्छेयुः। तदर्थं सः वदति न केवलम् एतत् प्रमाणद्वयं प्रदर्शितम्, अस्माकमपि शास्त्रे एवमेव
उप्रत्ययान्तानि प्रातिपदिकानि किं पुल्लिङ्गानि एव विशेषविध्यभावे। यदि विशेषविधिः स्यात् तर्हि वस्तुतस्तु विशेषविध्यभावे उप्रत्ययान्तानां पुंस्त्वस्य व्याकरणे निर्णीतत्वात् वेदभाष्येऽपि जसादिषु छन्दसि वावचनमिति नाभावाभावः इत्युक्तेः पशुशब्दस्य नित्यपुंस्त्वनिर्णयात्। सः वदति एतावत्पर्यन्तं पशुशब्दः नित्यपुल्लिङ्गः इत्यत्र प्रमाणं नास्ति इति प्रमाणद्वयं प्रदर्शितम्। अवगतं वा? क्रमशः पशुशब्दस्य नित्यपुंस्त्वे एव न इत्यनेन नित्यपुंस्त्वविशिष्टत्वेन एव शब्दः ग्राह्यः। तद्वाच्यार्थनिष्ठलौकिकं लिङ्गं त्यक्तुं शक्यते व्यक्तिशब्दवत् इत्येव सः पृष्टवान्। तदर्थं किम् उक्तवान्? व्यक्तिशब्दः यद्यपि नित्यस्त्रीलिङ्गः तथापि पशुशब्दः नित्यपुल्लिङ्गः इत्यत्र प्रमाणं नास्ति इति उक्तवान्। प्रमाणं तदनन्तरं प्रमाणद्वयं प्रदर्शितं। मीमांसा सिद्धान्तरूपं प्रमाणं तत्र पश्वे इत्यादि छान्दस इति मास्तु। छान्दसः इत्युक्ते तत्र नियम अबद्धः इति स्यात्, नियमबद्धः नास्ति इति स्यात्, तथा मास्तु। तत्र पश्वे इति तावत् स्त्रीलिङ्गे प्रयुक्तः इति स्वीक्रियताम्। छान्दसंना என்ன ஆயிடும்னா வஸ்துதா அங்கே நாபாவம் வரணும், அதை விட்டுட்டு வேதம் இஷ்டத்துக்கு வந்து நாபாவம் வர்ற இடத்துல புரிதா छान्दसः इति नैव उच्यतां मया यदि उच्यते तर्हि तत् त्यज्यताम्। अदावद् वेदे तावत् नाभावं विहाय यदि प्रयुज्यते तर्हि सः शब्दः स्त्रीलिङ्गे एव प्रयुज्यतेன்னு சொல்லணும், அப்படி சொல்லணும்। छान्दसहன்னு சொல்ல அந்த இடத்துல சொல்லக்கூடாது। ஆனால் एतत् प्रमाणद्वय विषये तावत् सः किम् आक्षिपति, अयं छान्दसः प्रयोगः स्यान्नाम इत्युक्ते वस्तुतः पुंस्त्वविशिष्ट पशु प्रातिपदिकमेव तत्र इष्टं, परन्तु वेदे तावत् किं सर्वस्यापि आदेशस्य तत्र वैकल्पिकत्वात् बहुलं छन्दसि बहुलत्वात् अत्र नाभावः न आदृतः, परन्तु अर्थः तावत् पुंस्त्वमेव आदृतम् इति सः वदेत्। तादृशदोषः तस्मिन् पक्षे विद्यते, तस्मिन् किं कुत्र हेतौ विद्यते। तत्र मीमांसाशास्त्रे एवं निर्णयः कृतः इत्युक्ते किमर्थं मीमांसानिर्णयं त्वं पश्यसि इति तादृश आक्षेपः स्यात्। अतः स्वकीयमेव सिद्धान्तं प्रदर्शयति। किमिति चेत् पशुशब्दस्य नित्यपुंस्त्वे प्रमाणं नास्ति इति खलु उक्तं, नास्ति इति आदाय सर्वम् इदानीं वर्णितम्। इतः परं तावत् पशुशब्दस्य नित्यपुंस्त्वमेव इति तादृशविरुद्धं हेतुं स्वीकृत्य सर्वं साधयति। वस्तुतस्तु विशेषविध्यभावे उप्रत्ययान्तानां पुंस्त्वस्य व्याकरणे निर्णीतत्वात् पुंस्त्वं व्याकरणे निर्णीतं, तर्हि पशु इति अयं शब्दः नित्यपुल्लिङ्गः एव गृह्यताम्। उप्रत्ययान्तः विशेषविधिः नास्ति, नित्यपुल्लिङ्गः। वेदभाष्येऽपि जसादिषु छन्दसि वावचनम् इत्युक्ते इदानीं सु औजस् अम् औट् शस्, इदानीं जस् सु औ तत्र छन्दसि वावचनं जसादिषु जस् इत्यादिषु ये ये आदेशाः विहिताः व्याकरणेन ते आदेशाः विकल्पेन एव भवेयुः, कदाचित् न भवेयुः इति वेदभाष्ये विद्यते। तर्हि किम् अस्याः पङ्क्तेः कः अभिप्रायः इत्युक्ते, यद्यपि वेदे पश्वा इति विद्यते, नाभावः किमर्थं तत्र न श्रूयते इति पृष्टे जसादिषु छन्दसि वावचनम् इत्युक्तत्वात् आङ्गूणास्त्रियाम् इत्यस्य विकल्पः वेदे इति किं वदति, वेदभाष्यं वदति। कः अभिप्रायः इत्युक्ते पश्वा इत्यत्र पुल्लिङ्गं तत्र
तत्र पुंस्त्वविशिष्टं पशुपदार्थं मनसि निधाय अपि पश्वा इति वेदे प्रयोगः साधुः इति प्रयोगः एकः एव। इतः पूर्वं कः विचारः पश्वा इति स्त्रियां प्रयुक्तः इति निर्दिष्टम्। इदानीं तावत् पश्वा इति अयं प्रयोगः पुंसि अपि भवति इति उच्यते। पुरुषदा परस्परविरुद्धमानप्रमाणो। तर्हि पश्वा इत्यत्र पशुशब्दः नित्यपुल्लिङ्गः एव, नाभावः किमर्थं नास्ति इति पृष्टे जसादिषु छन्दसि वावचनमित्यनेन नाभावः न दृश्यते। एवञ्च पश्वा इति पुल्लिङ्गेपि भवितुमर्हति, पशुना इति पुल्लिङ्गे एव इति स्वतः सिद्धं। पश्वा इति तावत् नाभावः न दृश्यते, तथापि पुल्लिङ्गे भवति। पश्वे इत्यत्रापि किं नास्ति, तत्र किं गुणः नास्ति वा, घेर् इति गुणः नास्ति। एवं गुणः नास्ति इति तत्सर्वं वेदे अङ्गीकृतमित्युक्ते तत्रापि पुमान् पशुः इति स्वीकर्तुं शक्यते। वस्तुतस्तु विशेषविध्यभावे उप्रत्ययान्तानां पुंस्तस्य व्याकरणे निर्णीतत्वात् निर्णयः इति एकः हेतुः। वेदभाष्येपि जसादिषु छन्दसि वावचनमिति नाभावाभावः इत्युक्तेः द्वाभ्यां हेतुभ्यां पशुशब्दस्य नित्यपुंस्त्वनिर्णयात्। इतः पूर्वं नित्यपुंस्त्वे मानाभावः इत्युक्तम्। एतद् मानद्वयं प्रदर्शितं, तद् मानद्वयं दुर्बलमिति कृत्वा तत् त्यक्तं द्वितीय प्रकृते। तर्हि कः निर्णयः, तर्हि किं गृह्यते युष्माभिः? पशुना इत्यत्र यदि तत्र नित्यपुंस्त्वम् इति, यदि नित्यपुंस्त्वम् इत्युक्ते व्यक्तिशब्दे विषये ये विचाराः ते अत्रापि सम्भवन्ति। व्यक्तिशब्दविषये किं कृतम् इत्युक्ते पदार्थनिष्ठ लौकिकं लिङ्गं तावत् अनादृत्य शास्त्रीयं लिङ्गं स्वीकृत्य पदार्थः गृहीतः, पदार्थस्य कार्ये अन्वयः इति। पदार्थस्य तादृशरूपेण पदार्थस्य यदि कार्ये अन्वयः, तर्हि लौकिकलिङ्गस्यापि लौकिकलिङ्गविशिष्टत्वेनापि तथा पदार्थः अन्वयति किल। केवलं वाच्यत्वं नास्ति, वाच्यकोटौ तस्य प्रवेशः नास्ति। वाच्यकोटौ यद्यपि वाच्यकोटौ प्रवेश अभावेपि कार्ये अन्वयः बहूनां भवति। प्रीदा लोकसिद्धं नाद्। अत्र आगच्छ इति तत्र कञ्चित् उद्दिश्य वदति, सः आगमनवेलायां कञ्चुकं धृत्वा आगच्छति। ननु तावत् कञ्चुकं धृत्वा आगच्छ इति मया न उक्तमतः गच्छतु इति न वदति किल। कञ्चुकसहितस्य कार्ये अन्वयः भवति किल। तद्वदेव पदार्थगताः बहवः धर्माः भवितुमर्हन्ति। इदानीं घटमानय इत्युच्यते, घटत्वविशिष्टं घटः आनीयते, विशिष्टः घटः आनीयते, परन्तु तत्र रक्तवर्णविशिष्टः इत्युक्ते न रक्तवर्णः मया न उक्तः, अतः रक्तवर्णं त्यक्त्वा घटत्वविशिष्टघटम् इति अस्ति वा? नास्ति किल। तद्वदेव अत्रापि। परन्तु अस्य कः अभिप्रायः इत्युक्ते व्यक्तिशब्दप्रयोगविषये यथा वा लौकिकलिङ्गस्य पुंस्त्वस्य कार्ये अन्वयः अनुभूतः, तद्वत् अत्रापि यदि शब्दः नित्यलिङ्गत्वेन स्वीक्रियते, नियतलिङ्गत्वेन स्वीक्रियते, तदानीम् इदं सौकर्यं विद्यते इति सः दृष्टवान्। किं सौकर्यं? लौकिकग्रहणवेलायां लौकिकलिङ्गं त्यक्त्वा शास्त्रीयलिङ्गविशिष्टत्वेन पदार्थस्य ग्रहणं कृत्वा ग्रहणेनापि तस्य पदार्थस्य लौकिकलिङ्गविशिष्टपदार्थस्यापि कार्ये अन्वयः भवति इत्युक्ते छाग्यादीनां यागे प्रयोगः भवति इति तव अभिप्रायः। तिष्ठतु, तादृशक्लेशः अस्ति, परन्तु क्लेशशब्दः मास्तु। अनिष्टस्य अर्थस्य निवृत्तिः केन प्रकारेण इत्युक्ते तत्र मन्त्रवर्णमादाय इत्युक्ते छागो वा मन्त्रवर्णात् इति न्यायेनैव निर्णयः। कः निर्णयः? लौकिकस्त्रीत्वविशिष्टपशुपदार्थस्य ग्रहणं नास्ति। कथं? पशुशब्दः नित्यस्त्रीलिङ्गः, पशुशब्दः नेतलिङ्गः नास्ति इति एतत् सर्वम् आदाय न। पशुशब्दः नित्यपुल्लिङ्गः यदि आद्रियते तदानीं किं भवति? स्त्रीत्वविशिष्टपशुव्यक्तेः यागे अन्वयः स्यात्। अन्वयः प्राप्तः। प्रथमपक्षे तावत् अन्वयः न प्राप्तः, द्वितीयपक्षे तावत् शब्दस्य नियतलिङ्गत्वेन स्वीकारात्, नियतपुंस्त्वेन स्वीकारात् प्राप्तिः विद्यते। प्राप्तस्य निवृत्तिः, पूर्वपक्षे तावत् प्राप्तिरेव नास्ति। इदानीं प्राप्तस्य निवृत्तिः कथम् इत्युक्ते तत्र
छागस्य वपायाः मेधसः इति मन्त्रः विद्यते। मन्त्रे छागस्य इति पुल्लिङ्गशब्दः प्रयुक्तः। एवञ्च छागस्य इति पुल्लिङ्गशब्दस्य प्रयोगात् पुंस्त्वविशिष्टपशुपदार्थः एव ग्राह्यः। एवञ्च पशुना यजेत इत्यत्र पशुशब्दः नित्यपुल्लिङ्गः एव अस्तु। नित्यपुल्लिङ्गत्वात् शास्त्रीयपुंस्त्वविशिष्टपशुपदार्थस्य ग्रहणं तन्निष्ठलौकिकस्त्रीत्वस्य अनादरः केनापि प्रकारेण पुंस्त्वविशिष्टपदार्थस्य यागे अन्वयः इति यदि यत् प्राप्तं तस्य निवृत्तिः तावत् अदं करेक्टाக சொல்லிட்டுருக்கேன் மாத்திட்டேன் அதாவது स्त्रीत्वं स्त्रीत्वविशिष्टपशुपदार्थस्य प्राप्तिः तस्य निवृत्तिः तावत् अन्येन मन्त्रेण क्रियते। मन्त्रे तावत् छागस्य। एवञ्च द्वाभ्यामपि प्रकाराभ्यां पशुशब्दः नित्यपुल्लिङ्गः इति स्वीकारपक्षे तावत् मन्त्रवर्णेन निर्णयः। मन्त्रवर्णेन पशुशब्दः नियतलिङ्गः नास्ति इत्यत्र शब्दस्य पुल्लिङ्गे प्रयोगात् तदानीं तावत् स्त्रीत्वविशिष्टस्य न ग्रहणं। यदा तावत् शब्दः नियतलिङ्गः विद्यते तदानीं केनापि लौकिकलिङ्गेन विशिष्टस्य पदार्थः केनापि लौकिकलिङ्गेन विशिष्टः अस्तु नाम तथापि शास्त्रीयलिङ्गविशिष्टत्वेन तस्य पदार्थस्य ग्रहणं कार्ये अन्वयः भवति। तस्य तावत् अन्येन वाक्येन निवृत्तिः। शब्दः यदा तावत् अनियतलिङ्गः विद्यते पूर्वपक्षे विचारे शब्दः यदा अनियतलिङ्गः विद्यते अनियतलिङ्गस्थले यदा न इति आदेशः प्रयुज्यते तेन किं भवति अस्मिन् सन्दर्भे अयं पशुशब्दः पुंसि एव। पुंसि इत्युक्ते अर्थगतलिङ्गानुरोधेन अर्थगतलिङ्गं मनसि निधाय एव शब्दः। किं कारणं तत्र तव चाय्स् विद्यते। एवञ्च पशुशब्दः पुंसि अपि प्रयोक्तुं शक्यः देवदत्त अजशब्दवत्। अजशब्दः पुंसि अपि प्रयोक्तुं शक्यः स्त्रियामपि प्रयोक्तुं शक्यः इति अवस्थायां यदि स्त्रियां प्रयुज्यते तर्हि कदा प्रयुज्यते अर्थगतलौकिकलिङ्गम् आधृत्य एव। तद्वत् द्वयोः अपि लिङ्गयोः प्रसक्तयोः तयोर्मध्ये स्त्रीलिङ्गं त्यक्त्वा पुल्लिङ्गं गृहीत्वा न इति भावः प्रयुज्यते इति चेत् अर्थगतं लौकिकं लिङ्गम् आदाय एव प्रयुज्यते इति निर्णयः। अतः शब्देषु एवं रीत्या भेदाः सन्ति इति सः अवगतं वा। प्रकृते छागो वा मन्त्रवर्णादिति न्यायेनैव निर्णयः। इतः पूर्वं यदुक्तं तत्सर्वम् अस्माकं वैयाकरणानां सम्मतं नास्ति। तथापि मीमांसायां ते निर्णयं कुर्वन्ति। तथापि अयमेव मन्त्रवर्णे हि किम् अस्ति तत्र प्रकृते छागो वा मन्त्रवर्णात् इति सूत्रेण छागस्यैव ग्रहणं न अन्यपशोः इति निर्णीतः। तत एव छागस्य इति पुंस्त्वश्रवणात् पुंस्त्वविशिष्टस्यैव ग्रहणम् इति निर्णयः। छागप्रकाशनसमर्थः वाक्यविशेषः मन्त्रवर्णः। मन्त्रवर्णः नाम छागप्रकाशन इत्युक्ते पुल्लिङ्ग छागप्रकाशन छागबोधक प्रकाशनं नाम बोधनसमर्थः वाक्यशेषः स च छागस्य वपायाः इत्येव इति श्रूयते। तत्र छागस्य इति छाग्याम् असम्भावितं किं सः शब्दः पुल्लिङ्गः इति भवति। ततः पुंस्त्वनिर्णयः इति विस्तरेण प्रपञ्चितं भूषणे। श्रीगुरुभ्यो नमः।